ॐ नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। आदिशिव समारंभां शंकराचार्य मध्यमाम् आचार्य पर्यन्तां वंदे गुरु परंपरां। परम पूज्यानां पदवाक्य प्रमाण पारावारिणानां अस्मद् गुरुचरणानां चरणारविन्दयोः साष्टांगं प्रणिपत्य अस्माकं सर्वेषां पूज्यान् स्वामी चरणान् सश्रद्धं प्रणम्य अद्यतनं व्याख्यानम् आरभ्यते। अद्यतनीयः विचारः वर्तते अ इ उण इत्यादौ प्रत्येकं वर्णेभ्यः कार प्रत्ययो कुतो न भवति। तस्य समाधानाय शेखरकृद्भिः बाहुलकात् कार प्रत्ययोऽपि न इत्युक्तम्। तस्य शेखर ग्रन्थस्य अयम् आशयः यत् वर्णात्कारः इति वार्तिके रोगाख्यायां णबुलबहुलम् इत्यस्मात् सूत्रात् बहुलम् इत्यनुवर्तते। तेन वर्णात् कार प्रत्ययो भवति बहुलम् इति वार्तिकार्थः निष्पद्यते। अत्र अ इ उण इत्यादौ प्रत्येकं वर्णेभ्यः बाहुलकात् कार प्रत्ययः न जातः इति शेखरकारस्य आशयः। अधुना विचारणीयः अर्थः वर्तते वर्णात्कारः इति वार्तिकस्य अर्थः। यतोहि प्रवृत्तौ प्राप्तौ सत्यामेव बाहुलकात् कार प्रत्ययोऽपि न इति निषेधः युज्यते। अतः निषेध कथनात् पूर्वं वर्णात्कारः इति वार्तिकस्य कीदृशः अर्थः अंगीकृतः येन अ इ उण इत्यादौ प्रत्येकं वर्णेभ्यः कार प्रत्ययस्य प्राप्तिः आसीत्। तन्निषेधार्थं बाहुलकात् कार प्रत्ययोऽपि न इति शेखरकृद्भिः बाहुलकाश्रयणं कृतम्। शास्त्राणां सर्वेषामपि शास्त्राणां स्वीयोद्देश्यतावच्छेदकावच्छिन्य प्रवृत्तिः स्वीयोद्देश्यतावच्छेदकावच्छिन्नातिरिक्तस्थले प्रवृत्तिः न भवति। अतएव आद्गुणः इति शास्त्रम्।
विष्णुदयः इत्यत्र न प्रवर्तते। यतोहि आद्गुणः इति शास्त्रीयोद्देश्यतावच्छेदकम् अजव्यवहितपूर्वत्वविशिष्टावरणत्वम्। एवञ्च यत्र अजव्यवहितपूर्वत्वविशिष्टावरणत्वं भविष्यति तत्रैव आद्गुण इति शास्त्रस्य प्रवृत्तिः। विष्णु उदय इत्यत्र अजव्यवहितपूर्वत्वविशिष्ट उत्वं वर्तते, अजव्यवहितपूर्वत्वविशिष्टात्वं नास्ति। अतः स्योद्देश्यतावच्छेदकस्य विष्णु उदय इत्यत्र अभावात् आद्गुणः इति शास्त्रं न प्रवर्तते। तर्हि शास्त्राणां प्रवृत्त्यर्थं निवृत्त्यर्थं वा आवश्यम् उद्देश्य शास्त्रीयोद्देश्यतावच्छेदक ज्ञानम् आवश्यकम्। वर्णात्कारः इति वार्तिकस्य अ इ उण् इत्यादौ प्रवृत्तिः वक्तव्या वर्तते। उद्देश्यतावच्छेदकम् अस्ति तदा एव शास्त्रं प्रवर्तयितुं शक्यते। उद्देश्यतावच्छेदकाभावे शास्त्रस्य प्रवृत्तिः वक्तुं न शक्यते। हि वर्णात्कारः इति वार्तिकस्य उद्देश्यतावच्छेदकं किम्? उद्देश्यतावच्छेदक ज्ञानम् अर्थ ज्ञानं विना न संभवति। यावत् पर्यन्तं वर्णात्कारः इति वार्तिकस्य अर्थः नोच्यते तावत् पर्यन्तं वर्णात्कारः इति शास्त्रीयोद्देश्यतावच्छेदकस्य ज्ञानं न स्यात्। ज्ञानाभावे अत्र प्रवृत्तिः अस्ति अत्र नास्ति इति निर्धारयितुं वयं नैव शक्नुमः। अतः वर्णात्कारः इति वार्तिकस्य कः अर्थः? यदि वर्णात् इत्युक्ते वर्णात् इत्यत्र पंचमी विभक्तिः वर्तते। एवञ्च वर्ण शब्दात् कार प्रत्ययः भवति। अयमर्थः स्वीक्रियते तदानीम् अ इ उण् इत्यादौ कार प्रत्ययस्य प्राप्तिरेव नास्ति। वर्ण शब्दात् कार प्रत्ययः इत्यर्थ स्वीकारे तु व अ र ण अ इयम् आनुपूर्वी यत्र भविष्यति तत्रैव वर्णात्कारः इत्यस्य प्रवृत्तिः। अतः अ इ उण् इत्यादौ प्रवृत्तिरेव नास्ति। अधुना भवतां प्रश्नः स्यात् यत् वर्ण शब्दात् अर्थात वकारोत्तरवर्ती अकारोत्तरवर्ती रेफोत्तरवर्ती नकारोत्तरवर्ती अत्वरूपानुपूर्वी विशिष्टात् कार प्रत्ययः भवति। अयम् अर्थः एव कुतः स्वीकर्तुं शक्यते? तर्हि पूर्वपक्षी वदति वर्ण इति संज्ञा न वर्तते, अतः स्वं रूपं शब्दस्या शब्द संज्ञा। शब्दशास्त्रे या संज्ञा तां विना शब्दस्य आनुपूर्वी अपि वाच्यः भवति, आनुपूर्वी अपि वाच्या भवति। यथा अग्नेर्ढक् इत्यादौ अग्नि इत्यानुपूर्व्या एव ढक् प्रत्ययः विधीयते। तद्वत् अत्र व्याकरण शास्त्रे वर्ण इति संज्ञा विधायकं किमपि सूत्रं नोपलभ्यते। अतः वर्ण इति शब्दशास्त्रीया संज्ञा न वर्तते। अतः अत्र वर्ण शब्देन अग्निर्ढक् इत्यादाविव आनुपूर्व्याः प्राप्तिः आनुपूर्व्याः वाच्यत्वम् अस्तु। एवञ्च वर्ण इत्यानुपूर्वी विशिष्टात् कार प्रत्ययः अयमर्थः लब्धुं शक्यते। तथा च वर्णकारः अत्रैव कार प्रत्ययः स्यात्। अकारः ककारः इत्यादौ कार प्रत्ययः न स्यात्। तर्हि सिद्धान्ती वदति सत्यं पाणिनिना
वर्ण संज्ञा विधायकं किमपि सूत्रं यद्यपि न विरचितं तथापि पाणिनेः पूर्वं ये आचार्याः आसन् तेषान्नये अक्षराणां वर्ण संज्ञा आसीत् तामेव संज्ञां स्वीकृत्य भगवता पाणिनिना अष्टाध्याय्यामपि व्यवहारः कृतः। तदुपरि प्रश्नः स्यात् प्राचीनाचार्याणां नये अक्षराणां वर्णसंज्ञा आसीत् इत्यत्र किं प्रमाणम्? तर्हि भाष्यमेव प्रमाणम्। वर्णबाहु पूर्वसूत्रे वर्णबाहु पूर्वसूत्रे इति भाष्यवचनं वर्तते। पूर्वसूत्रे इत्युक्ते पूर्वाचार्याणां नये अक्षरस्य वर्णसंज्ञा आसीत् इति तस्य भाष्यवाक्यस्य अर्थः। तर्हि पूर्वाचार्याणां नये अक्षराणां वर्णसंज्ञा आसीत् इति कृत्वा वर्ण इति शब्दशास्त्रीय संज्ञा वर्तते। अतः वर्ण शब्दात् कार प्रत्ययः अयम् अर्थः वक्तुं न शक्यते अशब्द संज्ञायाः इति प्रतिषेधस्य सत्त्वात्। अतः वर्ण बोधकात् कार प्रत्ययः अयम् अर्थः अङ्गीकार्यः। वर्ण बोधकात् कार प्रत्ययः वर्ण बोधकः यः शब्दः तस्मात् कार प्रत्ययः। तर्हि अ इ उ एते शब्दाः वर्णबोधकाः वर्तन्ते अतः तस्मात् कार प्रत्ययः भविष्यति। तर्हि उच्यते वर्ण बोधकात् कार प्रत्ययः एतादृशार्थ स्वीकारे नीप शब्दात् टाप शब्दात् नीश शब्दात् अपि कार प्रत्ययस्य प्राप्ति स्यात्। यतोहि नीप ऋण्यभ्यो नीप इति सूत्रं वर्तते। अत्र नीप इत्यनेन ईकार एव बोध्यते। नीप प्रत्यय बोध्यः ईकारः टाप प्रत्यय बोध्यः आकारः नीश प्रत्यय बोध्यः ईकारः। तर्हि आकारः ईकारः वर्णः वर्तते। वर्ण बोधकः शब्दः भवति नीप नीस नीन टाप डाप चाप। अतः निवादि शब्देभ्यः अपि कार प्रत्ययस्य प्राप्ति स्यात्। एवंच नीपकारः टापकारः इत्यादि प्रयोगाणाम् आपत्तिः। अतः वर्णबोधकात् कार प्रत्ययः अयमपि अर्थः स्वीकर्तुं न शक्यते। यदि नीप टाप इत्यादि शब्देभ्यः कार प्रत्ययस्य आपत्तिवारणाय वर्णात्कार इत्यस्य वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् कार प्रत्ययः अयम् अर्थः स्वीक्रियते। तदानीं नीप शब्दात् टाप शब्दात् कार प्रत्ययस्य प्राप्तिः नास्ति। यतोहि वर्णात्कारः इत्यस्य वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् कार प्रत्ययः अयम् अर्थः स्वीकृतः। वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् कार प्रत्ययः। तर्हि अधुना पश्यन्तु नीप शब्दः नीप प्रत्ययः ईकारं बोधयति। अधुना बोध्यता वर्तते ईकारे। बोध्यतावच्छेदक धर्मः कः? नीप्त्वम्। टाप यदि आकारं बोधयति चेत् बोध्यतावच्छेदकः धर्मः टाप्त्वम्। तर्हि नीप शब्दः
नीत्वावच्छिन्नं बोधयति। टाप् शब्दः टाप्त्वावच्छिन्नं बोधयति। नीत्वं टाप्त्वं वर्णत्वव्याप्यो नास्ति। नीत्वं टाप्त्वं वर्णत्वव्याप्यः धर्मः न वर्तते। अधुना वर्णत्वव्याप्यत्वं नाम किम्? तर्हि वर्णत्वाभावाधिकरण निरूपित अवृत्तित्वं वर्णत्वव्याप्यत्वं। वर्णत्वव्याप्यत्वं नाम वर्णत्वाभावाधिकरण निरूपित अवृत्तित्वं वर्णत्वव्याप्यत्वं। पश्यन्तु, नीत्वं कुत्र तिष्ठति? नीप् इति वर्ण समुदाये। वर्ण समुदाये वर्णत्वं नास्ति। वर्णत्वं तु प्रत्येकम् अलि तिष्ठति। वर्ण समुदाये वर्णत्वं न तिष्ठति। अतः यत्र वर्णत्वं नास्ति तद् वर्णत्वाभावस्य अधिकरणं भविष्यति। तर्हि वर्णत्वं प्रत्येकम् अलि वर्तते। प्रकृतस्थले नीप् इत्यत्र नकारे, ईकारे, पकारे वर्णत्वम् अस्ति, किन्तु नीप् इति त्रयाणां वर्णानां समुदाये वर्णत्वं न वर्तते। अतः वर्णत्वाभावाधिकरणं भवति। नीप् इति समुदायः तन्निरूपित वृत्तित्वम् एव नीप्त्वे वर्तते। वृत्तित्वाभावः नास्ति। यथा बह्निव्याप्यः धूमः भवति खलु, तर्हि बह्निव्याप्यत्वं नाम बन्यभावाधिकरण निरूपित अवृत्तित्वं। बन्यभावाधिकरणं भवति जलहृदादि, तन्निरूपित वृत्तित्वं मीनशैवालादौ, आवृत्तित्वं धूमे भवति। अतः बह्निव्याप्यः धूमः इति वक्तुं शक्यते। तदवत् अत्रापि वर्णत्वव्याप्यत्वं नाम वर्णत्वाभावाधिकरण निरूपित अवृत्तित्वं। तर्हि वर्णत्वाभावाधिकरणं वर्णसमुदायः नीप् इति तन्निरूपित वृत्तित्वमेव वर्तते नीप्त्वे। अतः नीप्त्वं वर्णत्वव्याप्यो धर्मः न वर्तते। अतः वर्णत्वव्याप्य धर्मावच्छिन्नः ईकारः आकारः न भवति। अतः ईकार आकार वाचकत्वेपि निवादि शब्दानां ईकार आकार वाचकत्वेपि निवादि शब्देभ्यः कार प्रत्ययस्यापत्तिः नास्ति। अतः निवादि शब्देभ्यः कार प्रत्ययापत्तिवारणाय वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् कार प्रत्ययः अयमर्थः अंगीकार्यः। अधुना एतादृशार्थ स्वीकारे अ इ उ इत्यादौ प्रत्येकं वर्णेभ्यः कार प्रत्ययस्य प्राप्तिः भवति। यतोहि अकारः अत्वावच्छिन्नस्य बोधकः। अत्वं वर्णत्व व्याप्यो धर्मः वर्तते। एवञ्च वर्णत्व व्याप्यो धर्मः अत्वं, तदवच्छिन्नः अकारः, तद्बोधकः अ इ ऊण सूत्र घटकः अकारः। एवञ्च वर्णत्वावच्छिन्न वर्णत्व व्याप्य धर्मावच्छिन्न बोधकः अ इ ऊण सूत्र घटक अकारः इकारः उकारः भवति। अतः तस्मात् कार प्रत्ययस्य प्राप्तिः वर्तते। तद्वारणाय बाहुलकात् कार प्रत्ययोऽपि न इति शेखरकृद्भिः उक्तम्। तदुपरि पुनः प्रश्नः यत् वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् कार प्रत्ययः एतादृशार्थ स्वीकारेपि दोषवारणं कर्तुं न शक्यते। एतादृशार्थ स्वीकारेण भवद्भिः केवलं नीप् शब्दात् ताप शब्दात् दोषवारणं कृतं, किन्तु अन्यत्रापि दोषस्य प्रसक्तिः वर्तते। कुत्र? तर्हि इक् शब्दात् कार प्रत्ययस्य आपत्तिः, अच शब्दात् कार प्रत्ययस्य आपत्तिः, एच शब्दात् कार प्रत्ययस्य आपत्तिः। इत्युक्ते सर्वेभ्यः प्रत्यहारेभ्यः कार प्रत्ययस्य आपत्तिः।
एवमेव ह्रस्व शब्दात् दीर्घ शब्दात् कार प्रत्ययस्यापत्तिः प्लुत शब्दात् कार प्रत्ययस्यापत्तिः कथम् अधुना पश्यन्तु इक शब्देन कः बोध्यते इकारः उकारः ऋकारः लृकारः तर्हि बोध्यता कुत्र अस्ति इकारे उकारे ऋकारे लृकारे इकार वृत्ति धर्मः इत्वम् उकार वृत्ति धर्मः उत्वम् ऋकार वृत्ति धर्मः ऋत्वम् लृकार वृत्ति धर्मः लृत्वम् अधुना इत्वादयः धर्माः वर्णत्व व्याप्याः भवन्ति एवञ्च वर्णत्व व्याप्य धर्मावच्छिन्न भवति इकारः उकारः ऋकारः लृकारः तद्बोधकः शब्दः वर्तते इक् शब्दः अतः इक् शब्दात् कार प्रत्ययस्य आपत्तिः एवञ्च इकारः अचकारः हश्कारः इति प्रयोगाणाम् आपत्तिः स्यात् एवमेव अधुना ह्रस्व शब्देन कः बोध्यते एकमात्रिकः वर्णः ह्रस्व शब्देन एकमात्रिकः वर्णः बोध्यते तर्हि एकमात्रिकत्वम् वर्णत्व व्याप्यो धर्मः अस्ति एकमात्रिकत्वं वर्णे एव तिष्ठति घटादिषु एकमात्रिकत्वं स्थातुं न शक्नोति अतः एकमात्रिकत्वं वर्णवृत्ति धर्मः सच धर्मः वर्णत्व व्याप्योऽपि भवति एवञ्च वर्णत्व व्याप्यो धर्मः एकमात्रिकत्व रूपो धर्मः द्विमात्रिकत्व रूपो धर्मः त्रिमात्रिकत्व रूपो धर्मः अथवा एकमात्रिकत्वम् इत्युक्ते ह्रस्वत्वं द्विमात्रिकत्वम् इत्युक्ते दीर्घत्वं त्रिमात्रिकत्वम् इत्युक्ते प्लुतत्वं तर्हि वर्ण यथा एकमात्रिकत्वं वर्णत्व व्याप्यो धर्मः तद्वत् ह्रस्वत्वम् अपि वर्णत्व व्याप्यो धर्मः दीर्घत्वम् अपि वर्णत्व व्याप्यो धर्मः प्लुतत्वम् अपि वर्णत्व व्याप्यो धर्मः तर्हि वर्णत्व व्याप्य धर्मः ह्रस्वत्वं तदवच्छिन्नः ह्रस्वः तद्बोधकः भवति ह्रस्व शब्दः तर्हि ह्रस्व शब्दात् अपि कार प्रत्ययस्य आपत्तिः एवञ्च ह्रस्वकारः दीर्घकारः इत्यादि प्रयोगाणाम् आपत्तिः स्यात् किन्तु अयं प्रयोगः नेष्यते अतः इगादि शब्देभ्यः ह्रस्व दीर्घ प्लुतादि शब्देभ्यश्च कार प्रत्ययापत्ति वारणाय पुनः वर्णात्कारः इति वार्तिकस्य अर्थान्तरं क्रियते अत्र वर्ण इत्यस्यापि निवेशः क्रियते अर्थे वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् वर्णात् कार प्रत्ययः इदानीं वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् वर्णात् कार प्रत्ययः तर्हि पश्यन्तु वर्णत्व व्याप्य धर्मावच्छिन्न बोधकः नीप् शब्दः वर्तते किन्तु नीप् शब्दः वर्णः अस्ति राहुल जी नहीं है गुरुजी नहीं है गुरुजी नहीं है गुरुजी नीप शब्दः वर्णः न वर्तते वर्णत्व व्याप्य धर्मावच्छिन्नस्य बोधकः सन्नपि नीप शब्दः वर्णः नास्ति वर्णः इत्युक्ते अ इ उ रि लृ एते नीप शब्दः वर्णः नास्ति अतः अधुना नीप शब्दात् अपि कार प्रत्ययस्यापत्तिः नास्ति इगादि शब्दादपि कार प्रत्ययस्यापत्तिः नास्ति यतोहि इगादि शब्दाः वर्णत्व व्याप्य धर्मावच्छिन्न बोधकाः सन्ति किन्तु वर्णरूपाः न वर्तन्ते इक् इति कश्चन वर्णः नास्ति अयं तु वर्णसङ्घातः वर्णसमुदायः अतः वर्ण इक् इत्यस्य वर्णरूपत्वाभावात् इक् शब्दादपि कार प्रत्ययस्यापत्तिः नास्ति
हरस्व शब्दादपि कार प्रत्ययस्य आपत्तिः नास्ति। यतोहि यद्यपि हरस्व शब्दः वर्णत्व व्याप्य धर्मावच्छिन्न बोधकः तथापि हरस्व शब्दः वर्ण रूपः नास्ति। स वर्ण संघातः अतः हरस्व शब्दादपि कार प्रत्ययः नास्ति इति सिद्धान्ती वदति। तदुपरि प्रश्नकर्ता प्राश्निकः कथयति वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् वर्णात् कार प्रत्ययः इति अर्थे उच्यमानेपि न दोष निस्तारः। भवताम् एतद् व्यामोह मात्रं वर्तते यद् दोषाः वार्यन्ते, अधुना दोषः अस्त्येव। वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् वर्णात् कार प्रत्ययः इत्यनेन भवद्भिः अतिव्याप्तिः दोषः वारितः। इत्युक्ते यत्र कार प्रत्ययः नेष्यते स्म तत्र दोषः वारितः। नीप् शब्दात् कार प्रत्ययः नेष्यते स्म तत्र दोषः वारितः। इगादि शब्दात् कार प्रत्ययः नेष्यते स्म तत्र दोषः वारितः। हरस्वादि शब्दात् कार प्रत्ययः नेष्यते स्म तत्र दोषः वारितः। किंतु यत्र कार प्रत्ययः इष्यते तत्र कार प्रत्ययः न भवितुमर्हति। कुत्र? तर्हि ककारः, हकारः, खकारः। हकारः इत्यत्र कार प्रत्ययः इष्यते न वा? इष्यते। तर्हि हकारः इत्यत्र कस्मात् कार प्रत्ययः जातः? ह इति सस्वर व्यंजनात् कार प्रत्ययः। स्वर सहितात् व्यंजन शब्दात् कार प्रत्ययः। ह इति वर्ण संघातादेव कार प्रत्यय कृते हकारः इति उच्यते। सिद्धांत कौमुद्यां भवद्भिः पंक्ति दृष्टा स्यात् हकारादिष्वकारः। तर्हि तत्र हकारोत्तरवर्ती अकारः श्रूयते न वा? श्रूयते। अतः ह इति वर्ण संघातादपि कार प्रत्ययः इष्टः। इदानीम् अत्र इष्टः कार प्रत्ययः न स्यात्। यतोहि वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् वर्णात् कार प्रत्ययः एतादृशार्थ स्वीकारे हकारः सस्वर व्यंजनम् वर्णत्व व्याप्य हत्वावच्छिन्न बोधकः वर्तते, किंतु स वर्ण रूपः नास्ति। अयं वर्णः न अपितु वर्ण संघातः। तर्हि यथा इगादि शब्द स्थले इगादि शब्दानां वर्णत्व व्याप्य धर्मावच्छिन्न बोधकत्वेपि वर्ण रूपत्वाभावात् न कार प्रत्ययः इति भवद्भिः सिद्धान्तभिः प्रतिपादितं, तद्वत् इदानीम् इष्टस्थले हकारादिषु इत्यत्रापि ह शब्दस्य वर्णत्व व्याप्य धर्मावच्छिन्न बोधकत्वेपि ह इति वर्ण संघातस्य वर्ण रूपत्वाभावात् तस्मात् कार प्रत्ययस्य आपत्तिः कार प्रत्ययस्य प्राप्तिः वक्तुं न शक्यते, कार प्रत्ययः विधातुं न शक्यते। एवञ्च इष्टस्थले हकारः ककारः सर्वत्र व्यंजन स्थले सर्वत्र केवलं हल पदबोध्यात् ह अच् रहितात् ह इत्यस्मात् कार प्रत्ययः न भवति, अपितु ह इति सस्वरात् व्यंजनादेव कार प्रत्ययः भवति। तर्हि अधुना यत्र यत्र सस्वरात् व्यंजनात् कार प्रत्ययः इष्टः, सस्वरात् इत्यस्य स्वर सहितात् अच् सहितात् साचः व्यंजनात् कार प्रत्ययः इष्टः, तत्र सर्वत्रापि कार प्रत्ययः न स्यात्। एवञ्च वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् वर्णात् कार प्रत्ययः एतादृशार्थ स्वीकारे अतिव्याप्ति दोष वारणेपि
सस्वर व्यंजनात् कार प्रत्ययस्य इष्टत्वात् तत्र कार प्रत्ययः न स्यात् इति अव्याप्ति दोषः तदवस्थ एव। अधुना उच्यते यत् अस्तु वर्णात् इति निष्कासयामः, केवलं वर्णत्व व्याप्य पूर्वं वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् कार प्रत्ययः आसीत्, इदानीं धर्म इत्यस्य स्थाने जातेः निवेशः क्रियते। वर्णत्व व्याप्य जात्यवच्छिन्नात् कार प्रत्ययः अयम् अर्थः उच्यते। वर्णत्व व्याप्य जात्यवच्छिन्नात् कार प्रत्ययः। पूर्वं यदा नीप् शब्दात् टाप् शब्दात् कार प्रत्ययस्य आपत्तिः दत्ता आसीत्, तदानीम् अर्थः आसीत् वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् कार प्रत्ययः। भेदम् अवगच्छन्तु। यदा नीप् शब्दात् टाप शब्दात् कार प्रत्ययस्य आपत्तिः दत्ता आसीत्, तदानीं वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् कार प्रत्ययः अयम् अर्थः अंगीकृतः आसीत्। इदानीं धर्म इत्यस्य स्थाने जातेः निवेशः, तर्हि वर्णत्व व्याप्य जात्यवच्छिन्न बोधकात् कार प्रत्ययः। अधुना एतादृश अर्थ स्वीकारे अस्माभिः किं करणीयं वर्तते? नीप् शब्दात् कार प्रत्ययस्य प्राप्तिः न स्यात् इति वक्तव्यम्। ह्रस्व शब्दात् कार प्रत्ययस्य प्राप्तिः न स्यात् इति वक्तव्यम्। एवञ्च सस्वर व्यञ्जनात् कार प्रत्ययः स्यात् इति च वक्तव्यं वर्तते। अधुना पश्यन्तु, वर्णत्व व्याप्य जात्यवच्छिन्नात् कार प्रत्ययः एतादृशार्थः स्वीक्रियते, तर्हि नीप् शब्दात् कार प्रत्ययस्य प्राप्तिः न वर्तते। यतोहि नीप् शब्दः कस्य बोधकः? नीप्त्वावच्छिन्नस्य बोधकः। नीप् शब्दः नीप्त्वावच्छिन्नस्य बोधकः। यद्यपि नीप्त्वं जातिः भवितुमर्हति, किन्तु तत्र नीप्त्वे वर्णत्व व्याप्यत्वं नास्ति। नीप्त्वे वर्णत्व व्याप्यत्वं न वर्तते। नीप्त्वस्य कथंचित् जातित्वं जातिस्वरूपत्वं वक्तुं शक्यते। नीप्त्वं जातिः भवितुमर्हति, किन्तु जातौ किं विशेषणं दत्तं वर्तते? वर्णत्व व्याप्यत्वं। वर्णत्व व्याप्या या जाति तदवच्छिन्नस्य बोधकः यः शब्दः तस्मात् कार प्रत्ययः। तर्हि नीप्त्वं टाप्त्वं जातिः अस्तु, किन्तु तत्र वर्णत्व व्याप्यत्वं न वर्तते। अतः वर्णत्व व्याप्य जाति शब्देन नीप्त्वस्य टाप्त्वस्य ग्रहणं कर्तुं न शक्यते। अतः नीप्त्वावच्छिन्न बोधकात् नीप शब्दात् टाप्त्वावच्छिन्न बोधकात् टाप् शब्दात् कार प्रत्ययस्य प्राप्तिः नास्ति इति एकत्र दोषः पारितः। इदानीं इक् शब्दात् कार प्रत्ययस्य प्राप्तिः न भवति इति प्रतिपादनीयं वर्तते। अधुना इक् शब्दः इकारादि कांत समुदाय घटक वर्णस्य बोधकः। तर्हि केन रूपेण बोधकः? इत्वेन उत्वेन रूपेण बोधकः अथवा अन्येन केनचित् रूपेण बोधकः। तर्हि उच्यते यत् इक् शब्दः इक् पदवत्वेन रूपेण इकारादि शब्दानां बोधकः वर्तते। इक् शब्दः इक् प्रत्याहारः इकारं बोधयति उकारं बोधयति। केन रूपेण? इक् पदवत्वेन रूपेण। अर्थात
इक् शब्दः इत्वावच्छिन्नम् उत्वावच्छिन्नं न बोधयति, अपितु इक् पदावच्छिन्नं बोधयति। इक् पदवान् भवति इकारः, उकारः, ऋकारः, लृकारश्च। एवमेव सर्वत्रापि संज्ञास्थले अस्माभिः वैयाकरणैः अवगन्तव्यं यत् संज्ञा शब्दाः तत्तत् पदावच्छिन्नम् अर्थम् एव बोधयन्ति। यथा हरस्व संज्ञा वर्तते तर्हि हरस्व शब्दः हरस्व पदावच्छिन्नं बोधयति। प्रत्ययः वर्तते संज्ञा तर्हि प्रत्ययः अण्त्वावच्छिन्नं सुप्त्वावच्छिन्नं न बोधयति, अपितु प्रत्यय पदावच्छिन्नं बोधयति। प्रातिपदिकं वर्तते, प्रातिपदिकं रामत्वावच्छिन्नं, रमात्वावच्छिन्नं, कृष्णत्वावच्छिन्नं न बोधयति, अपितु प्रातिपदिक पदावच्छिन्नं बोधयति। तर्हि अधुना इक् शब्दः कम् अर्थं बोधयति? इक् पदावच्छिन्नं बोधयति। इक् पदं जाति रूपं न वर्तते, अपितु इक् पदं व्यक्ति स्वरूपं जाति रूपं न वर्तते। अतः इगादि शब्दानां इक् पदावच्छिन्नानां बोधकत्वात् इगादि शब्देभ्यः कार प्रत्ययस्य प्राप्तिः न वर्तते। एवमेव ह्रस्व शब्दः ह्रस्व एकमात्रिकत्वावच्छिन्नं न बोधयति सिद्धान्ते, अपितु ह्रस्व पदावच्छिन्नम् एव बोधयति। ह्रस्व पदं न जाति रूपं, जातिः न वर्तते ह्रस्व पदम्। अतः ह्रस्व शब्दस्य वर्णत्व व्याप्य जात्यवच्छिन्न बोधकत्वाभावात् न कार प्रत्ययस्य प्राप्तिः। अ शब्दात् कार प्रत्ययस्य प्राप्तिः वर्तते, यतोहि अ शब्दः अत्वावच्छिन्नं बोधयति। अ इति संज्ञा न वर्तते, अतः अत्वं वर्णत्व व्याप्य जातिः वर्तते। तदवच्छिन्न बोधकः अशब्दः, तस्मात् कार प्रत्ययस्य प्राप्तिः अस्ति। सस्वर व्यञ्जनादपि कार प्रत्ययः इदानीम् उपपादयितुं शक्यते। अधुना सस्वर व्यञ्जनं ह इति हत्वावच्छिन्नस्य बोधकः। हत्वं वर्णत्व व्याप्य जातिः वर्तते, अतः वर्णत्व व्याप्य जातिः हत्वं तदवच्छिन्नः ह तद्बोधकः ह अ इति सस्वर व्यंजनं वर्तते। अतः तस्मात् कार प्रत्ययस्य प्राप्तिः अस्ति। तेन हकारादि, इकारादि, ककारादि इत्यादि प्रयोगाः प्रामाणिकाः साधयितुं शक्यन्ते। अतः वर्णत्व व्याप्य जात्यवच्छिन्न बोधकात् कार प्रत्ययः अयम् अर्थः अस्तु इति सिद्धान्ती चिन्तयति। तदुपरि पूर्वपक्षी वदति एतादृशार्थ स्वीकारेपि दोषनिस्तारः न कर्तुं शक्यते। कथम्? अधुना तत् शब्दः वर्तते, तत् शब्दः, तत् शब्दः कस्य बोधकः? बुद्धिस्थत्वोपलक्षित तत्तद्धर्मावच्छिन्नस्य बोधकः। तच्छब्दः बुद्धिस्थत्वोपलक्षित तत्तद्धर्मावच्छिन्नस्य बोधकः। एवञ्च यदि बुद्धिस्थः वर्णः भवति तर्हि वर्णस्य बोधकः तच्छब्दः भविष्यति न वा? नूनं भविष्यति। यथा पश्यन्तु, ककारम् उच्चारयामि तं शृणु। अहं ककारम् उच्चारयामि तं शृणु इति वाक्यं मया इदानीं प्रयुक्तम्। अधुना तच्छब्देन कस्य बोधः भवति? ककारस्य। ककारम् अहं
उच्चारयामि तं शृणु इत्येतत् वाक्यघटक तच्छब्देन ककारस्यैव ग्रहणं। तर्हि अधुना कत्वं वर्णत्व व्याप्य जातिः वर्तते। वर्णत्व व्याप्य जाति भवति कत्वं तादृश जात्यवच्छिन्नः ककारः तद् बोधनेच्छया उच्चरितात् तच्छब्दात् कार प्रत्ययस्य आपत्तिः एवञ्च तत्कारः इत्यादि प्रयोगाणामपि आपत्तिः स्यात्। तर्हि इदानीम् अव्याप्तेः वारणं तु वर्णत्व व्याप्य जात्यवच्छिन्न बोधकात् कार प्रत्ययः इति अर्थेन कृतः, किन्तु अव्याप्तेः वारणं कृतं, किन्तु वर्णत्व व्याप्य जात्यवच्छिन्न बोधकात् तच्छब्दात् प्राप्तस्य कार प्रत्ययस्य वारणं वर्णत्व व्याप्य जात्यवच्छिन्न बोधकात् कार प्रत्ययः अनेन अर्थेन न भवति। अतः तच्छब्दात् कार प्रत्ययस्य आपत्तिः तदवस्था। एतद् दोषवारणाय सिद्धान्तिभिः अन्यः परिष्कारः वक्ष्यते, तत् श्वः वक्ष्यामि। छात्राणां यदि प्रश्नः वर्तते चेत् कृपया वदन्तु। श्रूयते महोदय? तत्र तृतीयः वर्णात्कारः इत्यत्र तृतीयः यः अर्थः उक्तः तत्र वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् वर्णात् करप्रत्ययः भवति। इत्यत्र वर्णात्कारः इत्यत्र वर्णात्कारः इति वार्तिके वर्णादिति एकः एव शब्दः पठितः, पुनः वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् इति शब्दः कुतः अनुवर्तते वा? अनुवर्तन्ते न। अधुना वर्णात्कार प्रत्ययः, तर्हि वर्ण इत्यानुपूर्व्याः कार प्रत्ययः न इष्टः, अपितु वर्णबोधकात् कार प्रत्ययः। तर्हि वर्णे वर्णबोधकः बोधकात् कार प्रत्ययः, तर्हि वर्णे बोध्यता वर्तते। यस्मात् कार प्रत्यय चिकीर्षितः तत्र बोधकता अस्ति। बोध्यतावच्छेदकः कश्चन धर्मः अंगीकार्यः, बोधकतावच्छेदकश्च कश्चन धर्मः अंगीकार्यः। तर्हि स च धर्मः कः इदानीं? तर्हि बोध्यतावच्छेदकतया अभिष्टः धर्मः कः? तर्हि वर्णत्व व्याप्य धर्मः बोध्यतावच्छेदकतया अभिष्टः। तेन वर्णत्व व्याप्य धर्मावच्छिन्न निष्ठ बोध्यता निरूपित बोधकताश्रयात् कार प्रत्ययः अयम् अर्थः लभ्यते। वर्णात्कारः इति शब्दादेव, वर्णात्कारः इत्यस्मादेव वर्णत्व व्याप्य धर्मावच्छिन्न निष्ठ बोध्यता निरूपित बोधकताश्रयात् कार प्रत्ययः अयम् अर्थः तस्मादेव लभ्यते। यथा पश्यन्तु, कम्बुग्रीवादि मत पदार्थस्य वाचकः घट शब्दः इति उच्यते, अथवा घट शब्दस्य घटः अर्थः। तर्हि घटत्वावच्छिन्न निष्ठ वाच्यता निरूपित वाचकतावान् घट शब्दः अयम् अर्थः लभ्यते न वा? आम्, लभ्यते एव। तद्वदेव वर्णबोधकात् कार प्रत्यय इत्यस्य अर्थः वर्णत्व व्याप्य धर्मावच्छिन्न निष्ठ बोध्यता निरूपित बोधकताश्रयात् कार प्रत्ययः। अवगतम्? आम्, अवगतं, परन्तु तत्र वर्णादित्यत्र वारद्वयम् उक्तं खलु, वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् वर्णात्। वर्णादिति पदम् अस्ति एव। किं किम्?
तत्र तत्र वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् करप्रत्ययः इति अर्थे सति ह्रस्वकारः इत्यादौ अति व्याप्तिः। भवतां शब्दः सम्यक्तया न श्रूयते। तत्र वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् करप्रत्ययः इति अर्थे सति ह्रस्वकारः इत्यादौ अति व्याप्तिः भवति खलु। हाँ, अतः किमुक्तं वर्णत्व व्याप्य धर्मावच्छिन्न बोधकात् वर्णात् करप्रत्ययः। हाँ, उक्तं सत्यम्। अतः तत्र प्रश्नः कः? अतः तत्र वर्णात् इत्यपि उक्तं पुनः सत्यं। वर्णा अधुना वर्ण शब्देनैव बोधकात् प्रत्ययः। हाँ, आशयः अवगतः। पुनः वर्णात् इति कुतः आगतमिति? आमां वर्णात्कारः इत्यत्र एकः एव वर्णात् इति पदम् उक्तं। सत्यं सत्यम्। अधुना वर्णात् इत्यस्य अर्थः वर्णबोधकात्। अधुना वर्णबोधकात् इत्यस्य परिष्कारः वर्णत्व व्याप्य धर्मावच्छिन्न निष्ठ बोध्यता निरूपित बोधकताश्रयात्। तर्हि बोधकताश्रयत्वेन कः अभिप्रेतः इति जिज्ञासायां वर्ण एव बोधकताश्रयत्वेन अभिप्रेतः। वर्णत्वावच्छिन्न वर्णत्व व्याप्य धर्मावच्छिन्न बोध्यता निरूपित बोधकताश्रयः कः भविष्यति? वर्ण एव। घटत्वावच्छिन्न बोध्यता निरूपित बोधकताश्रयः कः भविष्यति? घटः एव भविष्यति। तर्हि वर्णत्व व्याप्य धर्मावच्छिन्न बोध्यता निरूपित बोधकताश्रयः कः भविष्यति? वर्ण एव। वर्णः एव भविष्यति। अतः वर्ण इति तु अर्थात् लभ्यते। अवगतम्? अस्तु महोदय, अवगतम्। हाँ। आचार्य प्रणामः। शुभङ्करः वदामि। हाँ, प्रणामः प्रणामः। महोदय आचार्य, इदं तत्र अर्थैकवाक्यत्वस्य लक्षणं किं भवति? नाम एकवाक्यता त्रिविधा भवति, पदैकवाक्यता, वाक्यैकवाक्यता, अर्थैकवाक्यता। तत्र अर्थैकवाक्यत्वस्य लक्षणं? महोदय, भवतां शब्दाः मया श्रोतुं नैव शक्यन्ते। मन्ये अहम् अद्य नेटवर्क् समस्या अस्ति। पुनः आचार्य श्रूयते वा? अन्यैः श्रूयते महोदय। शब्दः अन्यैः श्रूयते। महोदय, सः वदति आचार्याः श्रूयते। अर्थैकवाक्यतायाः लक्षणं किमिति? आचार्य श्रूयते वा? इतः पूर्वं कः वदति स्म? अधुना वर्णात्कारः इति वार्तिके प्रश्नं कृतवान्, सः वदतु, तस्य शब्दः श्रूयते। कः वदति स्म? कः पृष्टवान् आसीत्? सः वदतु। महोदय, तस्य प्रश्नः अस्ति यत् अर्थैकवाक्यतायाः लक्षणं किम्? अर्थैकवाक्यतायाः लक्षणमपि निरूप्य निरूपक भावापन्न विषयता प्रयोजकत्वम् अर्थैकवाक्यत्वम्। अधुना अर्थैकवाक्यता पदैकवाक्यता इति कुतः भवति पश्यन्तु। यदा परिभाषाणां पदोपस्थापकत्व पक्षः स्वीक्रियते तदा पदैकवाक्यता। यदा अर्थोपस्थापकत्व पक्षः स्वीक्रियते तदा अर्थैकवाक्यता। अर्थैकवाक्यता इत्युक्ते परिभाषा शास्त्राणि विधिशास्त्रे पदं नोपस्थापयति अपितु विधिशास्त्र घटक शब्दस्यैव
अभीष्टे अर्थे तात्पर्यं ग्राहयति। पश्यन्तु, इको यणचि इत्यत्र इक इत्यस्य अर्थः इकस्थाने, अचि इत्यस्य कः अर्थः अभीष्टः? अजव्यवहित। इक इत्यस्य पूर्वत्व विशिष्ट इक, अयम् अर्थः अभीष्टः। अच इत्यस्य अजव्यवहित पूर्वत्व, अजव्यवहित, इक इत्यस्य पूर्वत्व विशिष्ट इक, अयम् अर्थः अभीष्टः वर्तते। तर्हि अर्थैक वाक्यता पक्षे तस्मिन् इति निर्दिष्टे पूर्वस्य इयं परिभाषा अज पदस्य अजव्यवहित इत्यर्थे तात्पर्यं वर्तते। इक पदस्य पूर्वत्व विशिष्टे इति तात्पर्यमस्ति इति तात्पर्यमेव ग्राहयति, तत्र पदं नोपस्थापयति। तर्हि यदा अर्थम उपस्थापयति, अर्थ विशेषे तात्पर्यं ग्राहयति, तदानीं अर्थैक वाक्यता। अवगतम्? हरि ओम, न श्रूयते? हरि ओम महोदय, श्रूयते? आमां महोदय, श्रूयते श्रूयते। महोदय, जी, आशीष जी। हाँ महोदय, महोदय मम संशयः कि हाँ सः श्रुतं मन्ये, तेन श्रुतं मन्ये। मम संशयः किञ्चित् विषयः बहिर्भूतः अस्ति। भवान् ह्यः उक्तवान् परम प्रयोजनमस्ति मोक्षः, अस्तु, किन्तु तत्र भगवान् श्री शङ्कराचार्यः तत्र चर्पटपञ्जरिका स्तोत्रे उक्तवान् नहि नहि रक्षति डुक्रीं करणे इति। तर्हि अत्र विवक्षितं किमपि विरुद्धम् अस्ति न वा? सम्राट जी वदन्तु, किं वदन्ति एते? महोदय, गुरुजी महोदय आशिषः कथयति यत् भवद्भिः ह्यः उक्तमासीत् यत् परम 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 प्रयोजनमस्ति मोक्षः एव, परन्तु तेन दृष्टमस्ति आचार्यैः शङ्कराचार्यैः। राहुल जी बोलिए। हाँ, वदन्तु, एते किं वदन्ति? प्रश्नं एतेषां प्रश्नं वदन्तु। भवता उक्तं यः उक्तं यत् परम प्रयोजनमस्ति मोक्षः इति व्याकरणशास्त्रस्य अधिमा राजपद्धतिः इति। तत्र भगवान् शङ्कराचार्यः उक्तं खलु नहि नहि रक्षति डुक्रीकरणे, तर्हि तद् विरुद्धं खलु। अधुना विरोधः नास्ति भो। व्याकरणाध्ययनस्य परम प्रयोजनमस्ति मोक्षः। तर्हि व्याकरणाध्ययनेन मोक्षः प्राप्यते चेत् नहि नहि रक्षति डुक्रीकरण इत्यनेन अधुना विरोधः कथम्? अधुना केवलं शब्दस्मरणे सति, शब्दपारायणे सति डुक्रीकरणे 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 इति शब्दपारायणे सति मोक्षः न, अपितु कदा मोक्षः? तर्हि ज्ञानपूर्वक शब्द प्रयोगे, ज्ञानपूर्वक शब्द प्रयोगे मोक्षः। अधुना पश्यन्तु, भगवत्पादैः किं प्रतिपादितं? ब्रह्मज्ञानं कदा भवति? तत्त्वमसि इत्यादि वाक्यजन्यं यदा अपरोक्ष ज्ञानं भवति तदा मोक्ष प्राप्तिः, स्वस्वरूप प्राप्तिः।
तर्हि अधुना वेदांत नयेपि मोक्ष प्राप्त्यर्थं तत्त्वमसि इत्यादि श्रुतिवाक्यजन्यं ज्ञानम अपेक्षते न वा? अपरोक्षम ज्ञानम अपेक्षते न वा? आशीष जी। महोदय अपेक्षते। अपेक्षते तर्हि केवलं तत्त्वम् अहं केवलं अधुना ज्ञानं न जातं, भवतां संस्कृतं न जानाति अथवा जानात्यपि, तर्हि तत्त्वमसि एतावत् मया उक्तं, भवन्तः अर्थं ज्ञातवन्तः अस्य, तर्हि भवतां ब्रह्म साक्षात्कारः जातः वा? न जातः। यतोहि मदुच्चरितात् तत्त्वमसि इत्यस्मात् वाक्यात् यः अर्थबोधः जातः सः अर्थबोधः शाब्दः, अपरोक्ष ज्ञानं न जातम्। यदा तत्त्वमसि इत्यस्मात् वाक्यात् अपरोक्ष ज्ञानं जायते तदा एव ब्रह्मणः प्राप्तिः, ब्रह्मणः ज्ञानं संभवति। तर्हि केवलं भगवत्पादः पादस्य तात्पर्यं किमस्ति? नहि नहि रक्षति डुक्रीयकरणे इत्युक्ते केवलं डुक्रीयकरणे इति शब्दपारायणेन मोक्षः अवाप्तुं न शक्यते, अपितु ज्ञानपूर्वक शब्दप्रयोगः क्रियते। तेन शब्दप्रयोगेण अभ्युदयः भवति, तेन अभ्युदयेन च अंतःकरणस्य निर्मलता भवति। अंतःकरणं यदा निर्मलं जातं तदा तत्र ब्रह्म विषयकं ज्ञानं भवितुमर्हति। अतः एतत् शास्त्राध्ययनस्य प्रयोजनम्। अवगतम्? आम् महोदय, अवगतम्, स्पष्टम्। हाँ हाँ बोलिए। हाँ हाँ अधुना तदेव उभयोः भेदः कः अस्ति? पदैकवाक्यता पक्षे पदं परिभाषाशास्त्रं विधिशास्त्रे उपस्थापयति, उपस्थापनानन्तरम् अच पदार्थस्य निर्दिष्ट पदार्थेन साकम् अन्वयः भवति, किन्तु अर्थस्तु स एव। अर्थैकवाक्यता पक्षे पदोपस्थितिं विना एव अच अचिति सप्तम्यन्तस्य अजव्यवहित इत्यर्थे लक्षणा वर्तते, अप्रसिद्धा शक्तिः वा वर्तते इति तात्पर्यं ग्राहयति तस्मिन् इति निर्दिष्टे पूर्वस्य। हाँ, आप लोगों को गृह कार्य दिए थे। स्वार्थ बोध समाप्तः। हाँ, तो अ में वाक्य लक्षण ले जाना है, ई में वाक्य लक्षण ले जाना है। पद समुदाय नहीं, पद समुदाय कहेंगे तो अ ई उण जो है ये इसमें तो सौत्र अनुकरणत्वेन सौत्रत्वाच्च न वर्णेभ्यः विभक्ति उत्पत्ति ही, ये कहे ना नागेश भट्टी जी, तो पद समुदायत्व जाएगा। हाँ, तो इसीलिए और विचार कीजिए, फिर भी आपका विचार जो है विशिष्टार्थ विशिष्ट अर्थ पर शब्दत्वम वाक्यत्वम। हाँ, ये घटाइए।
हाँ हाँ एक घट में भी चला जाएगा फिर ये वाक्य लक्षण। नहीं नहीं नहीं, ऐसा लक्षण करें कि देवदत्तः गच्छति इस वाक्य में जाए, पश्य मृगो धावति यहाँ पे जाए, अ ई उण में जाए, लेकिन एक एक शब्द में घटहा पटहा मठहा यहाँ पे न जाए, ये भी अभिष्ट है ना। अरे तो अब विचार, इतना विचार किए ना, मैं अगर अभी बता दूंगा तो फिर कौतूहल समाप्त हो जाएगा, फिर आप विचार नहीं करेंगे। नहीं तो कहिए तो मैं बता दूं, इससे शिष्य की प्रज्ञा बढ़े, बुद्धि बढ़े, उसके लिए उसको कुछ कुछ सोचने के लिए दे देना चाहिए। अभी आपने 2 लक्षण सोचा, उसका उसका बुद्धि का विकास हुआ, बुद्धि का परिमार्जन हुआ कि नहीं। हम तो अभी उपलब्धि है, जब कहिए तब हम बताएं। अच्छा हाँ ठीक। नए बच्चे नहीं पूछते हैं कुछ। राजू है, अबीर है, ये सब पूछता ही नहीं कुछ। और देखते हैं कौन कौन है। फिर है अंकना है, अभिजीत जी तो पूछते हैं, विष्णु जी भी पूछते हैं, एक शाहा है, ये सब पूछते हैं, राजू है, ये सब पूछते ही नहीं है। बहुत है। कस्यचित् प्रश्नः वर्तते। डुक्रीकरणे इत्यनेन पूर्वं श्रुतमासीत् यत् इत्यनेन व्याकरणशास्त्रम् उपलक्षितं भवति। हाँ राहुल जी बताइए क्या पूछ रहे हैं। डुक्रीकरणे इति व्याकरणस्यैव उपलक्षणं, तन्नाम नहि नहि रक्षति डुक्रीकरणे, तत्र एवं भावः यत् व्याकरणशास्त्रपठनेन तथा प्राप्तुं न शक्यते इति श्रुतमासीत्। वो डुक्री नहीं नहीं रक्षति डुक्रीयकरणे इत्यनेन डुक्रीयकरणे इति व्याकरणशास्त्रस्य उपलक्षणम् इति कुतः भवद्भिः निर्धारितम्। यतोहि तथैव व्याकरण धातुपाठे पठितमस्ति, अतः तथा स्वीकारेण व्याकरणशास्त्रमेव बोधयितुम् इच्छति आचार्यः इति केषाञ्चन भावः। आचार्याणां कुत्र तात्पर्यं, केवलं डुक्रीयकरणे इति शब्दपारायणेन अस्मात् संसारात् भवतां रक्षा भवितुं नार्हति। अधुना यस्य स्वयमेव सिद्धान्तः वर्तते भगवत्पादस्य, ऋते ज्ञानान्न मुक्तिः, ज्ञानादेव मुक्तिः भवति। तर्हि अधुना तज्ज्ञानं व्याकरणशास्त्रेण स्यात्, वेदान्तशास्त्रेण स्यात्, मीमांसाशास्त्रेण स्यात्, सांख्ययोगशास्त्रेण स्यात्, तर्हि तेन ज्ञानेन मुक्तिः भवितुमर्हति। अधुना ज्ञानं तु तदेव, केवलं ब्रह्म विषयकं ज्ञानम्। अधुना पश्यन्तु, एकम् औषधं वर्तते, ज्वरनाशकम् एकम् औषधम् अस्ति। तद औषधं भवन्तः कोलकाता नगरादपि प्राप्तुं शक्यते, चेन्नई नगरादपि प्राप्तुं शक्यते, एवञ्च अत्र अगरतलातः अपि प्राप्तुं शक्यते। तर्हि कस्माच्चिदपि स्थानात् तदौषधं प्राप्तं चेत् ज्वरनिवृत्तिः भवितुमर्हति न वा? आम् आम् अर्हति।
अधुना मोक्षं प्रति कस्य कारणत्वम् अस्ति? ज्ञानं। ज्ञानस्य। आम्। उत्तम जी। आम् महोदय। मोक्षं प्रति कारणत्वं कस्य अस्ति? ज्ञानस्य। ज्ञानस्य। अधुना तज् ज्ञानं योगशास्त्रेण प्राप्तं तदापि तेन मोक्षः, व्याकरणशास्त्रेण प्राप्तं तदापि मोक्षः। ज्ञानम् अपेक्षते, तद् कीदृशं ज्ञानं? तर्हि तत्त्वमसि इत्यादि वाक्यजन्यं ज्ञानम्। अन्यथा पश्यन्तु, नहि नहि रक्षति डुक्रीकरणे इत्यस्य केवलं शब्दपारायणेन रक्षा भवितुं नार्हति, अयमर्थः नाङ्गीक्रियेत। तर्हि व्याकरणम् अजानन् तत्त्वमसि इत्यस्मात् वाक्यात् शाब्दबोधं शब्दबोधः न जायते व्याकरणं यदि न ज्ञायते। श्रूयते महोदय? ক্লাস শেষ হয়ে গেছে। স্যার চলে গেছেন? উত্তম। হ্যাঁ স্যার চলে গেছেন? হ্যাঁ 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 স্যার চলে গেছেন। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमामि।